ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिबृहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। भुवादिप्रकरणस्य अस्माकं क्रमे तत्र 20तमः पाठः अथवा 20 पाठः गतपाठः प्रवृत्तः। अस्मिन् 20 पाठे तत्र वयं सूत्रं पठितवन्तः तुह्योस्तादङ्गाशिष्यन्यतरस्याम् इति। तत्र अस्य सूत्रस्य अर्थः दृष्टः यत् आशिषि तुह्योः तातङ् इति आदेशः भवति, अन्यतरस्यां भवति, अर्थात् विकल्पेन भवति आशीर्वादार्थे। तर्हि पक्षे भवतु इत्यपि रूपं भवति, तातङ् युक्तं रूपं भवतात् इत्यपि भवति। तत्र अस्माभिः विशेषेण अत्र कश्चन सिद्धान्तः अपि श्रुतः। तत्र सिद्धान्तः अयं प्रतिपादितः पूर्वपक्षं श्रुत्वा यत् प्रकृते तातङ् इति ङिच्च इति परिभाषाबलात् अन्त्यस्य आदेशः स्यात्। नाम यस्य उक्तः तस्य अन्त्यस्य स्यात्। तु इत्यत्र अन्त्यस्य स्थाने उक्तः, अतः तस्य स्थाने भवेत्। एवमेव हि इत्यस्य अन्त्यस्य स्थाने उक्तः, अतः तस्य स्थाने भवेत्। यतोहि ङिच्च इति परिभाषा अनेकार्चित् सर्वस्य इत्यस्याः परिभाषायाः अपवादपरिभाषा भवति इति एतावता अस्माभिः पठितम् आसीत्। परन्तु केभ्यश्चित् कारणेभ्यः प्रकृते ङिच्च इति परिभाषा न प्रवर्तते इति अस्माभिः तत्र सिद्धान्तप्रतिपादनपूर्वकं पठितं। तत्र दृष्टं सिद्धान्तः अयं प्रतिपादितः यत् एषा ङिच्च इति परिभाषा तातङः ङित्करणसन्दर्भे न प्रवर्तते। तत्र कारणमिदं भवति, ङिच्च इति परिभाषा तत्रैव प्राबल्यं भजते यत्र क्वचित् ङिदनुबन्धः अर्थात् ङित्करणं केवलं तत्र नाम एकमेव प्रयोजनं भजेत, अन्यत्र तस्य व्यापृतिः न स्यात्। नाम अन्तादेशत्वेन एव तेन यदि भूयेत तर्हि एव तत्र ङिच्च इति परिभाषा प्रवृत्तिम् अर्हति, नान्यथा। तदर्थं तत्र अस्माभिः दृष्टं यत् अनङ् इत्यादिषु यद् ङित्करणं वर्तते तस्य फलमेकमेव, अन्त्यस्य स्थाने प्रवृत्तिः। अतः तत्र ङिच्च इति यदि न प्रवर्तेत तर्हि ङिच्च इति निरवकाशत्वं भजेत। निरवकाशत्वात् ङिच्च इति तत्र अपवादत्वेन प्रवर्तते। यस्य क्वापि अवकाशः एव न भवति तस्य अपवादत्वं भवति इत्यपि अस्माभिः श्रुतं। किञ्च येन न प्राप्ते यो विधिः आरभ्यते सः तस्य अपवादः इत्यपि अस्माभिः पूर्वं पठितमेव अस्ति। अत्रापि तद्विषये अस्माभिः श्रुतम्। अपि च तत्र तातङः विषये तु तथा नास्ति। यतोहि क्वचित् तातङ् तत्र गुणवृद्धेः निषेधार्थं तातङे विद्यमानं ङित्करणं प्रयोजनम् अर्हति, सप्रयोजनकं भवति।
क्वचिच्च सम्प्रसारणस्य निवारणार्थं च तातङ्गः ङित्करणं प्रयोजनाय भवति। तत्र स्तुतात् दुष्टात् इत्यादिषु प्रयोगेषु लघुपदगुणः न भवतु, तदर्थं तातङ्गः ङित्करणं प्रयोजनं वर्तते, नाम तस्य अवकाशः वर्तते। किञ्च तत्र उष्टात् इत्यादिषु च प्रयोगेषु तत्र सम्प्रसारणं भवतु इत्येतदर्थं तातङ्गः ङित्करणस्य प्रयोजनं वर्तते। नाम अन्यत्रापि लब्धावकाशम् इदं ङित्करणं भवति, अन्यत्रापि व्यवस्थां कर्तुम् इति भावः। अतः तातङ्गः ङित्करणपक्षे ङिच्च इति मन्थरं प्रवर्तते, मन्दं प्रवर्तते। यतोहि अयं नाम इदं ङित्करणं तत्र अन्तादेशाय एव न, अन्तादेशः इति तस्य प्रयोजनमेव नास्ति वस्तुतः। तस्य प्रयोजनं तु अन्यत्र अन्यविधं बहुविधं च वर्तते। अतः परत्वात् बाध्यते, नाम तुल्यबलत्वम् उभयोः प्रकृते, समबलत्वम् उभयोः प्रकृते उत्पन्नं भवति। यतोहि ङित्करणस्य प्रकृते प्रयोजनम् अन्यत् बहुत्र वर्तते, किञ्च ङिच्च इत्यत्र ङित्करणं नैव अनङ् इत्यादिषु यद् ङित्करणं वर्तते तस्य प्रयोजनं तु अन्तादेशार्थम् एव वर्तते। अतः तत्र साक्षादेव उक्तं मूले ङिच्च इति अयं यद्यपि अपवादः तथापि अनन्यार्थङित्वेषु अनङादिषु चरितार्थः, नाम अनङादिषु चरितार्थो भवति इति गुणवृद्धिप्रतिषेधसम्प्रसारणाद्यर्थतया सम्भवत्प्रयोजनङकारे तातङि मन्थरं प्रवृत्तः परेण बाध्यते इति। नाम तातङः विषये मन्थरं मन्दं प्रवर्तते। कुतः? यतः अन्यत्र तस्य चारितार्थ्यम् अस्ति। अन्यत्र सम्भवत्प्रयोजनकः यः ङकारः वर्तते, गुणवृद्धिप्रतिषेधसम्प्रसारणाद्यर्थतया सम्भवतप्रयोजनकः यः ङकारः, तत्रापि सशक्ति प्रवर्तते स्म अयं ङिच्च इति अपवादः। परन्तु तत्र अस्य प्रवृत्तिः अतः न जाता, यतोहि तत्र नाम तत्र ङित्करणं यद् वर्तते तस्य अन्यानि अपि प्रयोजनानि वर्तन्ते। अपि च अन्यत्र चरितार्थः अपि अस्ति। अनङादिषु चारितार्थ्यमपि अस्य वर्तते, नाम तेषु सर्वत्र चारितार्थ्यम् अस्य वर्तते यत्र ङित्करणस्य प्रयोजनान्तरमेव नास्ति। तातङि विद्यमानस्य तु बहूनि प्रयोजनानि वर्तन्ते। अतः तातङः विषये अन्यत्र चरितार्थः सन् ङिच्च इति अत्र न प्रवर्तते अपवादः। अपवादः अस्ति चेदपि अत्र समबलत्वम् आयाति। समबलत्वे सति तत्र परत्वात् ङिच्च इति बाध्यते। परत्वात् नाम अनेकाल्शित् सर्वस्य इत्यनेन बाध्यते इति तत्र उक्तम्। एवं खलु। अतः अत्र सर्वादेशः एव भवति इति विस्तरेण अस्माभिः पठितम्। अधुना च विस्तरेण अस्य सिद्धान्तस्य स्मरणम् एतदर्थमेव कृतं यत् विषयः एषः पूर्णतया अस्माकं स्पष्टः भवेत्। बहु किमपि श्रुत्वा अपि यदि भ्रमः जायते तर्हि अयं विषयः तु अवगन्तव्यः नूनमेव, यत् यदि तातङि ङित्करणस्य प्रयोजनान्तरमेव न भवति स्म तदा प्रकृते ङिच्च इति सूत्रम् अधिकबलं लभते स्म। एवं खलु। निरवकाशत्वात् अत्रापि प्रवर्तते स्म। परन्तु तातङि विद्यमानः अनुबन्धः ङित्, सः तु गुणवृद्धिनिषेधसम्प्रसारणाद्यर्थ
सम्प्रसारणादिषु सम्भवत्प्रयोजनकः अस्ति, तस्य अन्यत्रापि प्रयोजनानि वर्तन्ते। अन्यानि प्रयोजनानि एव न सन्ति तर्हि चेत् वक्तुं शक्नुमः स्म आम् निच्च इति अत्र अपवादत्वेन प्रवर्तेत इति। परन्तु अपवादः सन्नपि सः अत्र मन्थरं प्रवर्तते। मन्थरं नाम मन्दं प्रवर्तते। मन्दप्रवृत्तिकारणात् प्रकृते तस्य परत्वात् बाधः एव भवति। नाम परशास्त्रं यद् वर्तते तेन तस्य बाधः एव अत्र कृतः भवति इति। सम्यक् इति तत्र अस्माभिः पठितम्। प्रथमपुरुषस्य एकवचनस्य एव क्रियापदम् एतावता सिद्धं वर्तते। इदानीम् अग्रे लोटलकारस्य अन्यानि क्रियापदानि साधिनीयानि वर्तन्ते। प्रथमपुरुषस्य एकवचने अपि द्विविधं क्रियापदं तत्र अस्माभिः साधितं। तत्र भवतु भवतात् इति। भवतु इति विद्यादिषु अर्थेषु अपि भवति। भवतात् इति तु आशीर्वादार्थे एव भवति, परन्तु भवतात् इति अर्थे भवतु इत्यपि भवति। यतोहि तातङ् इति विकल्पेन, तातङ् इति अन्यतरस्यां नाम विकल्पेन प्रवर्तते इति भावः। समीचीनं। ततः इदानीम् अग्रे अस्माभिः द्रष्टव्यं वर्तते। तत्र प्रथमपुरुषस्य द्विवचने रूपं भवताम् इति, बहुवचने भवन्तु। भवताम् इति रूपं साधनीयं वर्तते। तदर्थं केचन विधयः केचन च विशेषाः तत्र पठनीयाः वर्तन्ते। ततः परमेव भवताम् इत्येतस्य रूपस्य सिद्धिः अस्माभिः कर्तुं शक्या। सम्यक्। तदर्थम् अग्रे सूत्रं पठ्यते। सूत्रं च वर्तते एवं लोटो लङ्वत् इति इत्यस्ति। तत्र लोटः इति एकं पदं भवति। तत्र लोटः इत्यत्र षष्ठीविभक्तेः एकवचनं भवति। सम्यक्। लङ्वत् इति तु यत्पदं वर्तते तत्पदं तु अव्ययपदं भवति। एवं किल? नाम वतिप्रत्ययान्तानाम् अव्ययत्वं भवति। अतः प्रकृते अपि लङ्वत् इति अव्ययपदं भवति। असकृत् अस्माभिः तत् श्रुतं वर्तते। तद्धितेषु तद्विषये व्यवस्था का वर्तते उक्ता इत्यपि अस्माभिः पठितमेव अस्ति। अस्तु। लङ्वत् इति कः अर्थः प्रकृते विद्यमानेन वतिप्रत्ययेन निरगच्छति इति चेत् व्याख्याता कथयति लङ् इव लङ्वत् इति। लङः इव लङ्वत्। कथमत्र वतिप्रत्ययः केन सूत्रेण कथयति? तत्र तस्यैव इति षष्ठ्यन्तात् वतिः इति। तद्धितेषु इदं विधानं पठितम् अस्ति अस्माभिः। किं? तत्र तस्यैव इति। अतः तत्र षष्ठ्यन्तात् वतिप्रत्ययः भवति। वतिप्रत्ययान्ताश्च अव्ययभूताः भवन्ति इति अस्माभिः तद्धितेषु विस्तरेण पठितं वर्तते। तद्धितश्च सर्वविभक्तिः इत्यादि विधानसामर्थ्यात्। तदाह लोटो लङ् इवेति मूले पश्यामः। सूत्रार्थं पश्यामः। कथं सूत्रार्थः कृतः वर्तते तत् पश्यामः। उच्यते लोटः लङः इव कार्यं स्यात् इति। नाम लोट् यः वर्तते तस्य लोटः लङः इव कार्यं भवति इति। तर्हि लङि कानि कानि कार्याणि भवन्ति तानि तु अस्माभिः नोक्तानि वर्तन्ते इति च तानि अपि वक्ष्यन्ते। नाम अयमपि एकः अतिदेशः वर्तते। एवं खलु? नाम तदेव लोटः लङः इव, नाम लङ् इति यः लकारः अथवा इति यः प्रत्ययः वर्तते यश्च अग्रे अस्माभिः पठिष्यते तस्य इव लोटः अपि कार्याणि भवन्ति इति। अग्रे कथयति ननु तर्हि लुङ् लङ् लृङ् षडुदात्तः इति अडागमोऽपि स्यात् इत्यतः आह। एवं खलु? लुङ् लङ् लृङ् षडुदात्तः इत्यनेन सूत्रेण अडागमः अपि अत्र प्रवर्तेत।
यतोहि लङ्लकारे तु अडागमः अपि भवति। यथा भूधातोः लङ्लकारे किं रूपं भवति? अभवत्। तद्वत् प्रकृते अपि लोट्लकारे अपि यथा लङि अडागमः भवति तद्वत् अत्रापि स्यात्। तथा चेत् अभवतु, अभवतात्, अभवताम्, अभवन्तु इत्यादीनि रूपाणि स्युः, परन्तु तानि रूपाणि कदापि श्रुतानि वा न। सुतरां तादृशानि रूपाणि एव न भवन्ति, एवं खलु। अतः तदेव कथयति, नाम तत्र समाधानं वक्ष्यते। आदुपक्षः नाम पूर्वपक्षः एव अयं स्थापितः वर्तते। कः? ननु तर्हि लुङ्लङ्लुङ्षौडात्तः इति अडभावः नाम इति अडागमोऽपि स्यात् इत्यतः आह तेनेति। मूले पश्यन्तु, तेन तामादयः सलोपश्च इति, एवं खलु। नाम लङ्वत् इति उक्तं वर्तते। कथयति व्याख्याता, लङः इति स्थानषष्ठ्यन्तात् वतिप्रत्यय आश्रयणेन इत्यर्थः। नाम तेन केन? नाम लङः इति स्थानषष्ठी वर्तते। तत्र स्थानषष्ठ्यन्तात् वतिप्रत्ययाश्रयणेन इति, नाम स्थानषष्ठ्यन्तात् वतिप्रत्ययः स्वीकृतः वर्तते। तर्हि कोऽर्थः? नाम लङः स्थाने यः आदेशः भवति, एवं खलु। तस्यापि यः आदेशः भवति, अथवा लङः स्थाने यः आदेशः भवति लङ्लकारे, तद्वत् अत्रापि भवेत् सः आदेशः। क्व? लोट्लकारे अपि इति तत्र उच्यते। तदेव कथयन्नस्ति, लङः इति स्थानषष्ठ्यन्तात् वतिप्रत्ययाश्रयणेन इत्यर्थः। वतिप्रत्ययस्य आश्रयणं स्थानषष्ठीं पुरस्कृत्य कृतं वर्तते इति, एवं खलु। कथयति, अडागमस्तु न लुङो विधीयते। अडागमः यः वर्तते सः लुङः स्थाने विधीयते वा? न खलु। कदापि लुङः स्थाने अडागमः विहितः इति श्रुतं वा? न किल। कथयति, किन्तु लङि अङ्गस्य इति भावः, परन्तु लङि परतः, एवं किल। नाम यदा लङ् परतः भवति तदा अङ्गस्य इति भावः, नाम अङ्गं यद् भवति तस्य अडागमः तत्र विधीयते, न तु तत्र लङः स्थाने अडागमः विधीयते। तदर्थं लङ् परतः अपेक्षितं भवति, एवं खलु। तदेव कथयति अग्रे, केन तामादयः केन वा सलोपः इत्यतः आह तथा हि इति। तदेव तत्र मूले उक्तं खलु, तेन तामादयः सलोपश्च। तर्हि तामादयः इति यानि कार्याणि वर्तन्ते, सलोपश्च यत् कार्यं वर्तते तत् केन, नाम केन सम्भवति इति, एवं खलु। कथयति, तथा हि इति अग्रे कथयति, तामादयः सलोपश्च यथा ज्ञायन्ते तथा स्पष्टम् उच्यन्ते इत्यर्थः इति। नाम स्पष्टतया वयं कथयिष्यामः, ते यथा ज्ञाताः भवन्तु इति भावः, एवं किल। इति एतावत् पठित्वा ततः परम् अत्र सूत्रम् उपस्थापयति तामादेशविधायकं। तच्च एवं सूत्रमस्ति, तस्थस्थमिपां तान्तन्तामः इति। तत्र सूत्रस्य पदच्छेदः द्रष्टव्यः। प्रथमं पदं सूत्रे भवति तस्थस्थमिपाम् इति, षष्ठीविभक्तेः बहुवचनान्तं भवति। तान्तन्तामः इति च प्रथमाविभक्तेः बहुवचनान्तं भवति। तत्र प्रथमस्य पदस्य विग्रहः भवति तश्च थश्च थश्च मिप् च, एवं खलु। तदेव व्याख्याता कथयन् अस्ति, तस् थस् थ मिप्, एवं खलु। कोऽर्थः? नाम तत्र क्व एते प्रत्ययाः वर्तन्ते इति अस्माभिः ज्ञायते। तस् इति प्रथमपुरुषस्य द्विवचने अस्ति, थस् इति मध्यमपुरुषस्य द्विवचने अस्ति, थ इति
तदेव मध्यमपुरुषस्य बहुवचनं भवति, मेपि इति उत्तमपुरुषस्य एकवचनं भवति। सम्यक्। तर्हि तत्र उच्यते तस्थस्थ मिप् येषां द्वन्द्वात् षष्ठी बहुवचनम् इति। नाम अत्र द्वन्द्वः वर्तते, द्वन्द्वात् तत्र षष्ठीविभक्तेः बहुवचनत्वं भवति इति। कथयति तां तं त त अम् येषां द्वन्द्वात् प्रथमः बहुवचनं। तत्र तां च तं च तश्च अं च तां तं तामः इतरेतरयोगद्वन्द्वसमासः भवति। पदद्वये अपि इतरेतरयोगद्वन्द्वसमासः एव भवति, एव अस्ति। सम्यक्। किं किमत्र अनुवर्तते? विषयः क्वत्यः वर्तते? विषयः एषः तृतीयाध्यायस्य चतुर्थपादस्य वर्तते। तत्रापि शताधिकशततमम् इदं सूत्रं भवति। किं? तस्थस्थमिपां तां तन्तामः इति। एवं किल। अग्रे उच्यते नित्यं ङितः इत्यस्मात् ङितः इत्यनुवर्तते। तदाह ङितश्चतुर्णाम् इति। तत्र मूले सूत्रार्थः द्रष्टुं शक्यते। ङितः चतुर्णाम् येषां तामादयः क्रमात् स्युः इति। एवं खलु। के तस्थस्थ मिप् एते यदा ङितः भवन्ति, ङितः स्थाने यदा विहिताः भवन्ति, यतोहि एते तु लादेशाः सन्ति। लस्य ङितः स्थाने यदि एते विधीयन्ते तर्हि एतेपि तत्र तेन सह सम्बन्धं प्राप्नुवन्ति। यदा टितः एते लादेशाः विधीयन्ते तदा एते अपि तेन सह सम्बन्धं प्राप्नुवन्ति। यद्यपि लोट् यः वर्तते सः मूलतः ङित् नास्ति, परन्तु लङ्वद्भावः तस्य कृतः इति कृत्वा अतिदेशवशात् तस्य ङित्वम् अस्माकं सविधे उपलब्धं भवति, अथवा अतिदेशवशात् तस्य वयं ङित्वं कथयामः। सम्यक्। अतः अतिदेशः कृतः वर्तते, अतः लोटः अपि ङित्वं जातं वर्तते। अतः प्रकृते तत्र नाम एते ये चत्वारः वर्तन्ते तेषां स्थाने क्रमशः तान् तमादयः तामादयः आदेशाः भवन्ति। तान् तन्तामः। एवं खलु। तान् तन् तृतीयः कः? तं त नैव तां तं त अम् इति। तां तं त अम् इति एते चत्वारः आदेशाः। तर्हि पश्यन्तु, वस्तुतः इदं कार्यं ङिल्लकारेषु अस्ति, परन्तु एतत् कार्यं सूत्रकारः टिल्लकारे लोटि अपि प्रापयन्नस्ति इति तस्य शब्दरचनायाः नाम शब्दशास्त्रस्य रचनायाः वैशिष्ट्यं भवति। सम्यक्। तदेव कथयति व्याख्याता ङितो लकारस्य आदेशभूतानाम् इत्यर्थः। नाम ङितः स्थाने ङित् यः वर्तते लकारः तस्य स्थाने ये आदेशाः विहिताः वर्तन्ते के तस्थस्थ मिप् एते चत्वारः ये आदेशाः विहिताः वर्तन्ते, एतेषां चतुर्णां स्थाने तत्र तामादयः आदेशाः भवन्ति इति सूत्रस्य अर्थः अत्र ज्ञेयः। तत्र मूले उक्तं ङितश्चतुर्णां येषां तामादयः क्रमात् स्युः इत्युक्तम्। एवं खलु। क्रमः तत्र अपेक्षितः, क्रमात् स्युः। एवं किल। तर्हि तत्र उच्यते क्रमात् स्युः नाम अयमर्थः कुतः आगच्छति? तत्र व्याख्याता कथयति यथासङ्ख्यसूत्रलभ्यमिदम् इति।
नाम यथासङ्ख्यमनुदेशसमानान् इति यदिदं सूत्रं वर्तते तत् सूत्रद्वारा इदम् अस्माकं कृते अत्र लभ्यते इति। यतोहि समसङ्ख्याकाः तत्र स्थानिनः वर्तन्ते, तर्हि अपि च आदेशः अपि समसङ्ख्याकाः नाम समानसङ्ख्याकाः यदि वर्तते तर्हि तत्र यथासङ्ख्यनियमः आगत्य उपतिष्ठते। नाम यथासङ्ख्यमनुदेशसमानम् इति नियमः आगत्य तत्र प्रवृत्तिं भजते। अतः तस्य अर्थः कः नाम तिपः स्थाने तां तिपः नैव तस् इत्यस्य स्थाने ताम् इत्येव आदेशः भवति, थस् इत्यस्य स्थाने तम् इति आदेशः भवति, थ इत्यस्य स्थाने तत्र कः थ इति अस्ति खलु, थ इत्यस्य त इति आदेशः भवति, मिप् इत्यस्य च स्थाने अम् इति आदेशः भवति इति भावः। तामादयः क्रमात् स्युः, तर्हि तामादयः के सन्ति चत्वारः, केषां केषां च स्थाने क्रमात् ते भविष्यन्ति इति विषयः तत्र उपस्थाप्यते। एवं खलु इत्यस्ति अस्य सूत्रस्य अर्थः। इदानीं वयम् अग्रे पश्यामः किमुच्यते। नाम एतेषां तु विधानं कृतं। नाम तिपः स्थाने तत्र क्षन्तव्यः तसः स्थाने ताम् इति भवति, अपि च थसः स्थाने तम् इति भवति, थस्य स्थाने त इति भवति, मीपः स्थाने अम् इति भवति। एतावान् विषयस्तु स्पष्टः। अधुना इतः अग्रिमं किमस्ति कार्यं तदस्ति अस्माभिः द्रष्टव्यं। तदर्थम् अग्रे सूत्रं पठ्यते। किं तद् इति चेत् नित्यम् इतः इत्यस्ति अग्रिमं सूत्रम्। अत्र नित्यम् इति भवति प्रथमान्तं, ङितः इति च भवति षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तम् इदं भवति। सम्यक्। तत्र तस्थस्थमिपान्तान्तं तामः इति सूत्रात् प्राक्तनं सूत्रम् एव इदं भवति अष्टाध्याय्याः क्रमे इत्यर्थः। सम्यक्। कथयति उत्तमपुरुषस्य एव अस्य सूत्रस्य प्रयोजनम्। उत्तमपुरुषे एव अस्य सूत्रस्य प्रयोजनं शाकल्यलोपवशात् अयादेशकारणात् लब्धः यकारः सः अत्र न श्रूयते। कथयति प्रसङ्गात् इह उपन्यस्तं। उत्तमपुरुषे एव अस्य प्रयोजनमस्ति, परन्तु प्रसङ्गवशात् अत्र अपि तस्य उपन्यासः कृतः इति भावः। कथयति स उत्तमस्य इति सूत्रम् अनुवर्तते। अस्य सूत्रस्य अत्र अनुवर्तनं भवति। तत्र सः इति षष्ठ्यन्तं नाम स उत्तमस्य, स इति मूलशब्दः भवति तत्र व्यञ्जनरूपः, तस्य षष्ठीविभक्तेः एकवचनं सः इति भवति। तेन उत्तमो विशेष्यते। उत्तमः तेन विशेष्यते, अतः तदन्तविधिः भवति इति। कथयति इतश्च लोपः इत्यतः लोपः इत्यनुवर्तते। तस्मात् सूत्रात् लोपः इत्यस्य अनुवर्तनं भवति। अग्रे कथयति तदाह सकारान्तस्य ङिदुत्तमस्य इति। तत्र सूत्रार्थं द्रष्टुं शक्नुमः। सकारान्तस्य ङिदुत्तमस्य नित्यं लोपः स्यात् इति। नाम ङिल्लकारेषु अथवा ङित् यः लकारः तस्य स्थाने यः जातः आदेशः तस्य उत्तमपुरुषे एकवचने यः श्रूयते सकारः आदेशस्य ङिदादेशस्य तस्य लोपः भवति इति। तदेव उक्तं ङिदुत्तमस्य नित्यं लोपः स्यात् इति। कथयति ङितो लकारस्य यः आदेशः उत्तमपुरुषः तस्य इत्यर्थः। एवं खलु।
ङिदवद्भावः अस्य लोटः कृतः एव वर्तते अस्माभिः, अतः अयमपि ङिदेव वर्तते। अग्रे कथयति वैतोऽन्यत्र इत्यस्मात् वाग्रहण अनुवृत्तिनिवृत्तये नित्यग्रहणम् इति। तस्मात् वाग्रहणस्य निवृत्तिः भवतु। वा एतः अन्यत्र इति यदुच्यते, तस्मात् वा इत्यस्य अनुवर्तनम् अत्र न भवतु, एतदर्थं नित्यग्रहणं कृतं वर्तते इति भावः। कथयति अलोन्त्यस्य इति अन्त्यलोपः, नाम षष्ठ्याः श्रवणकारणात् प्रकृते अन्त्यः यः अल् तस्य एव लोपः भवति इति भावः। सम्यक्। रूपं साध्यते तत्र भवताम् इति। कथयति लोटस्तस्, नाम लोट् लकारः वर्तते, तस्य स्थाने प्रथमपुरुषस्य द्विवचनस्य विवक्षायां लोटः स्थाने तस् इति आदेशः भवति। सम्यक्। कथयति तस्य तामादेशः, नाम तस् इत्यस्य स्थाने तामादेशः केन? तस्थस्थमिपान्तान्तन्तामः, परन्तु ततः अपि पूर्वं ङिदवद्भावः अवश्यं कर्तव्यः, नाम रूपसिद्धिः कथनवेलायां प्रकृते ङिदवद्भावः अवश्यं कर्तव्यः। नाम तत्र यः लोट् वर्तते तस्य सः यावता ङित् न सम्पत्स्यते तावता तस्य स्थाने एते आदेशाः भवितुं नार्हन्ति। नाम लोडादेशस्य स्थाने तावता एते आदेशाः भवितुं नार्हन्ति। अतः तस्य तामादेशः, नाम तसः स्थाने ताम् इति आदेशः भवति। का स्थितिः जायते? भूतां। कथयति अग्रे शप् गुणावादेशौ, नाम कर्तृशप् इत्यनेन शप् इति भवति, अपि च धातोः सार्वधातुकार्धधातुकयोः इत्यनेन गुणः भवति, तस्य च अवादेशः भवति। अतः तत्र भो भव अतां भवताम् इति रूपं सिद्धं तत्र भवति। अत्र भवान् भवतु, अत्र युवां नैव, अत्र भवन्तौ भवेताम्, क्षन्तव्यम्, अत्र भवन्तौ भवताम्। एवं रीत्या वाक्येषु अपि प्रयोगः अत्र कर्तुं शक्यते। सम्यक्। ततः अग्रे उच्यते न च तामादेशस्य सर्वादेशत्वात् प्राक् विभक्तित्वाभावात् न विभक्तौ तु स्माः इति निषेधः भावात् मकारस्य इति संज्ञा शङ्क्या। एवं खलु, नाम तामादेशः, तामिति आदेशः विधीयते खलु, कस्य स्थाने? तस् इत्यस्य स्थाने। तर्हि सर्वादेशात् पूर्वमेव विभक्तित्वाभावात्, नाम तावत् पर्यन्तम् अस्य विभक्तित्वं न भवति यावत् पर्यन्तं तत्र नाम तस् इत्यस्य स्थाने आदेशत्वेन अयं नागच्छेत्, यतोहि तस् इत्यस्य विभक्तित्वं वर्तते। ततः तस्य स्थाने विहितः यः आदेशः तस्यापि स्थानिवद्भावेन विभक्तित्वं भवति, वा न वा? एवं तर्हि तत्र तसः स्थाने एतावता ताम आदेशः न कृतः वर्तते, ततः पूर्वमेव, यदा तस्य विभक्तित्वं नास्ति ततः पूर्वमेव न विभक्तौ तु स्माः इत्यस्य तु प्रवृत्तिः न भवति इति कृत्वा मकारस्य इतसंज्ञा भवतु तत्र, यतोहि अयम् उपदेशः वर्तते। तस् इत्यस्य स्थाने विधीयमानः उपदेशः कश्चन वर्तते। अतः एतावता एतेन विभक्तित्वं न प्राप्तम्, अतः न विभक्तौ तु स्माः इत्यस्य
प्रवृत्तिः न भवति। सा प्रवृत्तिः तु आदेशानन्तरमेव भवति, परन्तु सर्वादेशात् पूर्वमेव प्रकृते अस्य स्थाने न अस्य यः वर्तते मकारः तस्य हलन्त्यम् इत्यनेन इतसंज्ञा स्यात्। इतसंज्ञा यदि सम्पन्ना तर्हि तु तत्र ता इत्येव भविष्यति। तर्हि ता इत्यस्य तस् इत्यस्य स्थाने आदेशः कृतः तर्हि मकारस्तु न लप्स्यते। न लप्स्यति इति कृत्वा रूपमपि भवताम् इति न सेत्स्यति। किं सेत्स्यति, किं लप्स्यते, भवता इति रूपं लप्स्यते। तच्च रूपं नेष्टं वा न वा। यदिष्टं तत्तु भवताम् इति भवति। तर्हि मकारस्य इति संज्ञा कथम् अत्र वार्येत। यतोहि न विभक्तौ तु स्माः इत्यस्य तु प्रवृत्तिः न भवति। अतः तत्र उच्यते कथयति संयोगान्तलोपेन मकारान्तप्रश्लेषेण उपदेशे अन्त्यत्वभावात्। नाम प्रकृते योऽयम् आदेशः वर्तते खलु ताम् इति, तस्य वस्तुतः स्वरूपं ताम् इति नास्ति, ताम् इति अस्ति। अर्थात् तत्र मकारद्वयं नाम एकः अन्योपि मकारः अत्र अस्ति, ताम् इति अस्ति। एवं खलु। कुतः, यतोहि तत्र यः सः मकारः वर्तते तस्य नाम वस्तुतः अत्र तामम इति यः मकारः अत्र द्वितीयः मकारः नाम अन्ते यः दृश्यते सः संयोगान्तः भवति। यदि तत्र मकारद्वयं वर्तते तस्य च संयोगान्तस्य लोपः इत्यनेन लोपः क्रियते वा न वा। अतः प्रकृते उपलब्धः अथवा श्रूयते यः मकारः साक्षात् सः तु न अन्त्यः। यस्तु अन्त्यः तस्य तु संयोगान्तस्य लोपः इत्यनेन लोपः कृतः। अतः लब्धः अवशिष्टः यः मकारः अथवा श्रूयते यः मकारः सः अन्त्यः नास्ति। अतः हलन्त्यम् इत्यस्य प्रवृत्तिरपि तत्र न भवति इति भावः। इति काचित् युक्तिः अत्र आश्रीयते। सम्यक्। अतः प्रकृते मकारस्य इति संज्ञत्वात् लोपः न भवति। तस्मात् तस् इत्यस्य स्थाने अयं मकारान्तः आदेशः एव भवति इति भावः। इति एतादृश्यः युक्तयः तत्र आश्रीयन्ते सिद्धान्तिभिः व्याख्यानबलात्। व्याख्यानञ्च लक्ष्यं दृष्ट्वा भवति। लक्ष्यं भवताम् इति अस्ति इति द्विवचनस्य रूपमपि सिद्धं। तर्हि पश्यन्तु अत्र लोटो लङ्वति इति सूत्रस्य तस्थस्थमिवां तां तन्तामः इति सूत्रस्य च आवश्यकता आपतिता। सम्यक्। इदानीं बहुवचनस्य रूपं साधनीयं। बहुवचने किं रूपं, भवन्तु इति रूपं भवति। तत्र कथयति व्याख्याता लोटो झेः अन्तादेशे नाम लोट् यः वर्तते तस्य स्थाने यः झिः इति लादेशः विधीयते लोट् प्रत्ययस्य स्थाने का स्थितिः जायते, भूझि। कथयति अन्तादेशे नाम अन्तादेशः क्रियते केन, सूत्रं पूर्वं पठितमस्ति खलु किं, झोन्तः। तर्हि भू अन्त इ, भू अन्ति। कथयति शपि गुणे अवादेशे नाम शप् इति विकरणप्रत्ययः क्रियते। एवं खलु। तत्र शपि सति तत्र नाम गुणः भवति। का स्थितिः जायते, नाम धातोः गुणः भवति भो अ अन्ति अवादेशे भव अ अन्ति भव अन्ति भव अन्ति इत्यवस्थायां कथयति द्वयोः अकारयोः पररूपे भव अन्ति इति लभ्यते।
एवं खलु कथयति पररूपे एरुः इति इकारस्य उकारे एरुः इति यत् सूत्रं वर्तते तत्र भवन्ति इत्यत्र यः इकारः श्रूयते अन्ते तस्य स्थाने उकारः भवति। यतोहि सः विषयः तु एकवचनाय एव उक्तः इति नास्ति, सः विषयः तु बहुवचनाय सर्वत्र लोटि यन्त्र भवति सः तु विषयः। अतः कथयति ईकारस्य उकारे भवन्तु इति रूपं, नाम भवन्तु इति रूपं तत्र सिद्धं भवति इति भावः। सम्यक्। ततः कथयति अथ लोटः सिपिशपि, नाम एतावता अस्माभिः प्रथमपुरुषस्य रूपाणि साधितानि, भवतु, भवतात्, भवतां, भवन्तु इमानि। इदानीं मध्यमपुरुषस्य क्रमः वर्तते। मध्यमपुरुषे तत्र लोटः स्थाने सिप् इति प्रत्ययः लादेशत्वेन विधीयते। सम्यक्। का स्थितिः लभ्यते? भू सि, अग्रे कथयन् अस्ति शपि, भू अ सि गुणावादेशयोः अर्थात् सार्वधातुकार्धधातुकयोः एचोयवायावः भो असि भव असि। सम्यक्। तदेव अग्रे कथयन् अस्ति भवसि इति स्थिते, नाम भवसि इत्यवस्थायाम् इत्यवस्थायाम् अग्रे उच्यते। नाम विशिष्टं कार्यमत्र किञ्चन कर्तव्यं वर्तते। अस्य सि इत्यस्य स्थाने हि इति आदेशः कर्तव्यः वर्तते। यद्यपि रूपं किमपेक्षितं, भव इत्येव रूपम् अपेक्षितं, तथापि कश्चन आदेशः अत्र सि प्रत्ययस्य स्थाने प्राप्तः भवति। तस्य अपेक्षा यद्यपि साक्षात् अत्र न वर्तते, अन्यत्र वर्तते, परन्तु प्रकृते प्राप्तिः वर्तते। प्राप्तेः व्याजेन तस्य अत्र सूत्रस्य कथनं क्रियमाणं वर्तते इति भावः। सम्यक्। कथयति अग्रे सूत्रम् अस्ति सेर्यपिच्च इति। तत्र सूत्रे पदच्छेदः आदौ द्रष्टव्यः। सूत्रे प्रथमं पदं भवति सेः इति। इदं षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं पदम् इदं भवति सेः। ततः हि तद्विषये व्याख्याता कथयन् अस्ति, पश्यन्तु। हि इति लुप्तप्रथमाकं, नाम तत् प्रथमान्तमेव वर्तते, परन्तु प्रथमायाः तत्र लोपः जातः वर्तते इति भावः। तृतीयं पदं भवति अपित् इति प्रथमान्तं भवति, च इति अव्ययपदं भवति। एवं खलु। अपित् इत्यत्र अपित् इत्यस्य तत्र विग्रहः ज्ञेयः। एवं खलु। न पित् अपित् इति तत्र नञ्तत्पुरुषसमासः ज्ञेयः। ततः कथयति अग्रे लोटो लङ्वत् इत्यतः लोट् इत्यनुवर्तते, नाम तस्मात् लोटः इत्यस्य अनुवर्तनम् अत्र भवति। क्व? सेर्ह्यपिच्च इत्यत्र कथयति तदाह लोटः सेर् इति, नाम मूले सूत्रार्थः द्रष्टव्यः। मूले सूत्रार्थः कथमुक्तः? लोटः सेः, नाम लोटः यः आदेशः भवति सि इति तस्य स्थाने सेः किमुच्यते? हि स्यात्, नाम हि इति आदेशः भवति। इकारान्तः एषः आदेशः भवति। हि स्यात् सः अपित् च। सः अपित् अपि क्रियते, यद्यपि सः पिदेव, परन्तु अपित्वं तस्मिन् आरोप्यते। एवं खलु। तर्हि भवसि इत्यवस्थायां भव अपि च अयं यः अत्र सि वर्तते सः सि तत्र कस्य स्थाने आगतः वर्तते? लोटः स्थाने आगतः वर्तते।
अतः अस्य सि इत्यस्य स्थाने हि इति आदेशो भवति। सम्यक्। अतः भव हि इति स्थितिः जायते, किञ्च अयं हि अपित् अपि सम्पाद्यते। नाम वस्तुतः अयं पित् भवति। कुतः? यतोहि यस्य स्थाने विहितः सः पित् अस्ति। कस्य स्थाने विहितः? सिपः स्थाने विहितः। सिपकः सि, सः पित्। अतः पितः स्थाने यः विहितः सः अपि स्थानिवद्भावेन पिदेव खलु भवति, अथवा पिदेव किल भवेत्, वा न वा? परन्तु सः पित् न भवति। एतेन सूत्रेण अयम् आदेशः, नाम पितः स्थाने यः आदेशः विहितः, पिदादेशः नाम पित् कः? सिप्। तस्य स्थाने कः विहितः? हि इति विहितः। अयं हि अपित् भवति। एवं किल? कथयति व्याख्याता। नाम सूत्रार्थः तु एतावता सम्पन्नः, परन्तु तत्र अपित्करणम् इत्यस्य प्रयोजनं किं तदुच्यमानं वर्तते। तदर्थं कथयति। स्तुहि इत्यादौ व्याख्यातारं पश्यामः। स्तुहि इत्यादौ सिप् स्थानिकस्य हेः पित्वात्। नाम स्तुहि तत्र स्तु धातुः भवति, तत्रापि सिप् इति प्रत्ययः लादेशः भवति, अर्थात् लोडादेशः भवति। तस्य लोडादेशस्य स्थाने हि इति विधीयते। कथयति सिप् स्थानिकस्य हेः पित्वात्। नाम यदि सः पित् स्यात्, पिदेव यदि स्यात्, तर्हि सार्वधातुकमपित् कथयति पित्वात् सार्वधातुकमपित् इति ङिद्वत्वाभावात्। नाम तस्य ङिद्वद्भावः न स्यात्। ङिद्वद्भावः केन आरोप्यते? सार्वधातुकमपित् कोऽर्थः? अपित् सार्वधातुकं ङिद्वत् भवति। तत् पठिष्यते, अग्रे पठिष्यते। अपित् सार्वधातुकं ङिद्वद् भवति। एवं किल? यदि एषः हि, स्तुहि इत्यत्र एषः हि पिदेव स्यात्, तर्हि अस्य ङिद्वद्भावः भवितुं नार्हति। एवं खलु? यदि एषः कथञ्चित् अपित् क्रियेत, तर्हि अपित् सार्वधातुकं ङिद्वत् स्यात्, तेन एतस्य ङिद्वद्भावः भविष्यति। ङिद्वद्भावः यदि स्यात्, तर्हि तत्र यदि गुणः यः प्राप्तः भवति तस्य निषेधः भविष्यति। नाम सार्वधातुकार्धातुकयोः इत्यनेन स्तु इत्यत्र उकारस्य यः गुणः प्राप्तः भवति तस्य निषेधः भवति। केन? ङिति च इत्यनेन। तस्य च सम्भवः कदा? यदा अयं हि ङित् सम्पत्स्यते। अयं च हि ङित् कथं वा भवितुमर्हति इति चेत्, यदा अस्य स्थाने तत्र तन्नाम यः विहितः, नाम सि इत्यस्य स्थाने विहितः यः हि, सः यावता अपित् न विधीयेत। अपिच्च विधीयते। केन विधीयते? एतेन सूत्रेण एव विधीयते, वा न वा इत्यस्ति विशेषः। नाम एतदर्थम् अपिद्वचनं तदेव कथयति। गुणे प्राप्ते अपिद्वचनं, नाम सद्यः तस्य प्रयोजनं न दृश्येत। भव इत्यत्र तु हि अपि न श्रूयते, अन्यत्तु किं। परन्तु अस्य हेः अपित्करणस्य प्रयोजनं स्तुहि इत्यादिषु स्फुटं भविष्यति। तच्च अग्रे, नाम अधुनैव तस्य रहस्यस्य विमोचनं कृतवान् व्याख्याता। कथयति एवञ्च ङित्वात् ङिति चेति गुणो न, तद् उक्तमेव। नाम अपित् सार्वधातुकं ङित्वद् भवति। अपित् एषः सार्वधातुकमपित् इत्यनेन सूत्रेण ङित्वत्वं प्राप्नोति। ङित्वद्भावप्राप्तेः अनन्तरं प्रकृते नाम गुणः न भवति। एवं खलु?
इति अत्रत्यः कश्चन विशेषः वर्तते, नाम अपित्करणस्य विशेषः भवति। अग्रे पुनः कथयति कञ्चन विचारं, सेः हि सेर् हि ङिच्च इत्येव तु न सूत्रितं, सेर्ह्यपिच्च इति उच्यते, परन्तु सेः हि ङिच्च नाम सेः स्थाने हि इति भवति, स च ङित् भवति इत्येवं रीत्या तु सूत्रार्थः अत्र न कृतः। कुतः तदेव कथयति, पितः सिपः अनुदात्तस्य, एवं खलु, नाम पित् यः वर्तते सिप् कीदृशस्य, अनुदात्तस्य, अनुदात्तौ सुपितौ इति एकं सूत्रं पठिष्यते अस्माभिः। पितः सिपः अनुदात्तस्य स्थाने हेः अपि अनुदात्तत्वापत्तेः इति। यदि इत्थं यदि सूत्रं क्रियेत, किं सेर्हि ङिच्च, सेः स्थाने हि यः विहितः सः हि ङित् अपि, ङित् चापि भवति, नाम ङित् च अपि, नाम च ग्रहणसामर्थ्यं तत्र तस्मिन् पित्वमपि स्थास्यति, परन्तु पित्वं तु सर्वात्मना तस्य नापेक्षितं, यतोहि पिताम् अनुदात्तत्वं भवति, केन, अनुदात्तौ सुपितौ इत्युच्यते, तेन। एवं खलु, अपि च अनुदात्तौ सुपितौ इति यदिदं सूत्रं, तद् यद्यपि अष्टाध्याय्यां एवं खलु, सुपितौ अनुदात्तौ सुपितौ तृतीयपादस्य तृतीयाध्यायस्य प्रथमपादस्य चतुर्थं सूत्रं भवति। तत्र कौमुद्याम् अग्रे पठिष्यते, सत्यम्, एतावता न पठितम् अस्ति अस्माभिः। नाम पितः ये वर्तन्ते तेषाम् अनुदात्तत्वं तेन विधीयते, एवं खलु। तर्हि तदेव अत्र उच्यते, किमुच्यते, यदि सः, नाम सेर्हि ङिच्च इति सूत्रं कृतं गुणनिषेधं पश्यता, केन गुणनिषेधः, ङिति चैत्यनेन, क्व स्तुहि इत्यादौ, तर्हि तावदेव यदि प्रयोजनं, तर्हि तु सेर्हि ङिच्च एतावदेव इदमपि सूत्रं कर्तुं शक्यते स्म। तत्र पितकरणस्य निषेधं कृत्वा पुनः सार्वधातुकमपि इत्यनेन ङितवद्भावम् आरोप्य तदनन्तरं तत्र ङिति चैत्यस्य निषेधः, एतावती दीर्घा यात्रा कुतः? सार्वधातुकमपि इत्यस्य अपेक्षा एव का, साक्षात् ङिद्वद्भावः उच्यताम् अस्य इति चेत् तथा न, सेर्हि ङिच्च इति यदि क्रियेत तर्हि सः पिदपि स्यात्, ङिच्च इति एतावद् वचने उक्ते सति तस्य पित्वं नापगच्छेत्। यदा ङिच्च इत्यत्र, सेर्हि ङिच्च इत्यत्र चकारोऽपि वर्तते, चकारग्रहणसामर्थ्यात् पिद्धर्मः अपि तस्मिन् अनुवर्तेत, अथवा पिद्धर्मः अपि तस्मिन् आगच्छेत्। सति तु पिद्धर्मे तत्र क्लेशः भवत्येव खलु, वा न वा? अतः तत्र एतावत् सूत्रं तु न कृतं। कुतः? यतोहि अस्य हि इत्यस्य अनुदात्तत्वमपि नापेक्षितम्। अतः एव साक्षात् पित्वस्य एव निषेधः उक्तः। सर्वाणि कार्याणि येन सिद्धानि भवेयुः। तदेव कथयन् पितस्सिपः अनुदात्तस्य स्थाने हेः अपि अनुदात्तत्वापत्तेः, नाम अयं हिः अपि अनुदात्तः स्यात् इति भावः। तदर्थम् अत्र साक्षात् अयम् अपित् भवतु इत्येव उक्तम् इति भावः। सम्यक् अग्रे कथयति, भावा हि इति स्थिते, नाम इत्यवस्थायाम् अग्रे उच्यते सूत्रं
किमस्ति अतो हे इति। तत्र अतः इति पञ्चम्यन्तं भवति। व्याख्याता कथयन् अस्ति अतः इति पञ्चमी, हेः इति षष्ठी भवति। तदेव कथयन् अस्ति हेरिति षष्ठी। षाष्ठमिदं सूत्रं वर्तते, वयं पश्यन्तः स्मः। चतुर्थः पादः, तत्रापि 5,100तमं सूत्रमिदं भवति। अग्रे कथयति चिणो लुक् इत्यतः लुगित्यनुवर्तते। एवं किल। तदाह अतः परस्येति नाम सूत्रार्थः द्रष्टव्यः। मूले अतः परस्य हेर्लुक् स्यात् नाम अकारात् परतः यदि अयं हि अस्ति तर्हि अस्य लोपः एव कर्तव्यः, लोपमेव इदं प्राप्नोति इति भावः। एवं खलु। ततः भव इति रूपं सिद्धं भवति। तर्हि भोः हि इत्यस्य लोपः एव यदि कर्तव्यः, किमर्थं हि इति विधानं कृत्वा तस्य लोपः नाम तस्य विधानमेव कुतः, यदि हि इति विधानानन्तरं तस्य लोपः कर्तव्यः। आदौ सम्यक्तया आहूय अलङ्करणं कृत्वा तदनन्तरं शिरश्छेदनम्। अलङ्कृत्य शिरश्छेदनं कुतः? आदौ एव तस्य अतिरिक्तस्य कार्यस्य अकरणं वरम्। दूराद्धिपङ्कस्य अस्पर्शनं वरम्। प्रक्षालनाद्धिदूरात् प्रक्षालनापेक्षया दूरात् पङ्कस्य अस्पर्शनं वरम्। एवं खलु। इति चेत् तत्र उच्यते तथा नास्ति भोः, सिपः हि इत्यस्य प्रयोजनम् अन्यत्र वर्तते। तदेव कथयन् अस्ति हि विधानं तु स्तुहि इत्याद्यर्थमिति भावः। नाम स्तुहि इत्यादीनां प्रयोगाणां सिद्धिः यथा स्यात् तदर्थम् अत्र हिः इति आदेशः उच्यते इति भावः। एवं खलु। ततः तत्र मध्यमपुरुषस्य एकवचनस्य एकं रूपं तु सिद्धं भवति। अपरमपि रूपं वर्तते। यतोहि तुह्योस्तातङ्गा शिष्यन्यत्र स्यामित्यस्य विषयः पूर्णतया समाप्तिं न गतः वर्तते। तु इत्यस्य स्थाने एव अस्माभिः तातङ्गः उदाहरणं दृष्टं, हि इत्यस्य स्थाने च तातङ्गः उदाहरणं मध्यमपुरुषस्य एकवचने भवति। एवं खलु। अतः तत्र भवतात् इति सिद्ध्यति। तदेव कथयति अग्रे आशिषि लोटः सिपि। एवं खलु। भू लोट् भू सिप् तस्य शेर्षपिच्च इति हि भावे भू हि शपि भू अ हि गुणावादेशयोः भो अ हि भव अ हि भव हि। अतो हेः इति लुकं परत्वात् बाधित्वा नाम अतो हेः इति लुक् तत्र प्राप्यमाणः भवति, परन्तु तस्य लुकः नाम हि इत्यस्य लुकः परत्वात् बाधः क्रियते। कुतः? यतोहि साप्तमिकम् अस्ति सूत्रं। किम्? अतो एतद् तुह्योस्तातङ्गा शिष्यन्यत्र स्याम्। अतः परत्वात् बाधित्वा तुह्योः इति पक्षे नाम तुह्योस्तातङ्गा शिष्यन्यत्र स्याम् इत्यनेन पक्षे तातङ् इति भावः नाम पाक्षिकः तातङ् प्रवर्तते। एकस्मिन् पक्षे तु यत्र तातङ् न प्रवर्तते तत्र तु अतो लोपः इत्यनेन लोपः भवत्येव, परन्तु पक्षे तत्र तातङ् इति प्रवर्तते एव। अतः तत्र भू भवतात् इति रूपं सिद्धं भवति। तर्हि आशीर्वादार्थे अन्यदपि रूपं भवतात् इति मध्यमपुरुषस्य एकवचने तत्र भवति सिद्धं। सम्यक् इति एतावान् विशेषः अत्र भवति। अत्र मध्यमपुरुषस्य अन्यानि रूपाणि अन्यरूपद्वयम् उत्तमपुरुषस्य चापि अन्यानि रूपाणि वयम् अग्रिमे पाठे साधयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।
श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहरतिवन्तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम् पूर्वार्थे कथिता स्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च बुहादिप्रकरणस्यास्य अस्माकं क्रमे अयम् एकविंशतितमः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः।